श्रीगणेशाय नमः। अथ श्री उमामहेश्वर स्तोत्रम्। उमा भगवती येयं ब्रह्मविद्येति कीर्तिता, रूपयौवनसम्पन्ना वधूर्भूत्वात्र शास्थिता। नानाजातिवधूनां हि बिम्बभूता महेश्वरी, यस्याः प्रसादतः सर्वः स्वर्गं मोक्षं च गच्छति। इह लोके सुखं तद्वत् जन्तुर्देवादिकोऽपि वा, ब्रह्मा विष्णुस्तथा रुद्र शक्राद्याः सर्वदेवताः। कटाक्षपाततो यस्या भवन्ति न भवन्ति च, पीनान्नतस्तनी प्रौढ जघना च कृशोदरी। चन्द्राननामीननेत्रा केशभ्रमरमण्डिता, सर्वाङ्गसुन्दरी देवी धैर्यपुञ्जविनाशिनी। काञ्चीगुणेन चित्रेण वलयाङ्गदनूपुरेः, हरिमुक्तादिसञ्जातैः कण्ठाद्याभरणैरपि। मुकुटेनापि चित्रेण कुण्डलाद्यैः सहस्रशः, विराजिता ह्यनोपम्या रूपाभूषणभूषणा। जननी सर्वजगतो द्वष्टवर्षा चिरन्तनी, तया समेतं पुरुषं तत्पतिं तद्गुणाधिकम्। ब्रह्मादीनां प्रभुं नाना सर्वभूषणभूषितं, द्विपिचर्मावृतं शश्वत् अथवापि दिगम्बरं। भस्मोद्धूलितसर्वाङ्गं ब्रह्ममूर्घौघमालिनं, तथैव चन्द्रखण्डेन विराजितजटातटं। गङ्गाधरं स्मेरमुखं गोक्षीरधवलोज्ज्वलं, कन्दर्पकोटिसदृशं सूर्यकोटिसमप्रभं। सृष्टिस्थित्यन्तकरणं सृष्टिस्थित्यन्तवर्जितं, पूर्णेन्दुवेदनाम्भोजं सूर्यसोमाग्निवर्चसं। सर्वाङ्गसुन्दरं कम्बु ग्रीवं चातिमनोहरम्। आजानुबाहुं पुरुषं नागयज्ञोपवीतिनं, पद्मासनसमासीनं नासाग्रन्यस्तलोचनं। वामदेवं महादेवं गुरूणां प्रथमं गुरुं, स्वयं ज्योतिः स्वरूपं तम् आनन्दात्मानमद्वयम्। यतो हिरण्यगर्भोऽयं विराजो जनकः पुमान्, जातः समस्तदेवानाम् अन्येषां च नियामकः। नीलकण्ठममुं देवं विश्वेशं पापनाशनं, हृदि पद्मेऽथवा सूर्ये वहनौ वा चन्द्रमण्डले। कैलासादिगिरौ वापि चिन्तयेद्योगमाश्रितः। एवं चिन्तयतस्तस्य योगिनो मानसं स्थिरम्,
यदा जातं तदा सर्व प्रपञ्चरहितं शिवं प्रपञ्चकरणं देव मवाङ्मनसगोचरं प्रयाति स्वात्मना योगी पुरुषं दिव्यमद्भुतं तमसः स्वात्ममोहस्य परं तेन विवर्जितं साक्षिणं सर्वबुद्धीनां बुद्ध्यादिपरिवर्जितम् उमासहायो भगवान् सगुणः परिकीर्तितः निर्गुणश्च स एवायं न यतोऽन्योऽस्ति कश्चन ब्रह्मा विष्णुस्तथा रुद्रः शक्रो देवसमन्वितः अग्निः सूर्यस्तथाकाशः कालः सृष्ट्यादिकारणम् एकादशेन्द्रियाण्यन्तः करणं च चतुर्विधम् प्राणाः पञ्चमहाभूता पञ्चकेन समन्विताः दिशश्च प्रदिशस्तद्वत् उपरिष्टादधोऽपि च स्वेदजादीनि भूतानि ब्रह्माण्डं च विराड्वपुः विराड् हिरण्यगर्भश्च जीव ईश्वर एव च माया तत्कार्यमखिलं वर्तते सदसच्च यच्च भूतं यच्च भव्यं तत्सर्वं स महेश्वरः। श्री उमा महेश्वर देवार्पणमस्तु। उमा भगवती येयं ब्रह्मविद्येति कीर्तिता रूपयौवनसम्पन्ना वधूर्भूत्वात्र शास्थिता नानाजातिवधूनां हि बिम्बभूता महेश्वरी यस्याः प्रसादतः सर्वः स्वर्गं मोक्षं च गच्छति इह लोके सुखं तद्वत् जन्तुर्देवादिकोऽपि वा ब्रह्मा विष्णुस्तथा रुद्र शक्राद्याः सर्वदेवताः कटाक्षपाततो यस्या भवन्ति न भवन्ति च पीनान्नतस्तनी प्रौढ जघना च कृशोदरी चन्द्राननामीननेत्रा केशभ्रमरमण्डिता सर्वाङ्गसुन्दरी देवी धैर्यपुञ्जविनाशिनी काञ्चीगुणेन चित्रेण वलयाङ्गदनूपुरेः हरिमुक्तादिसञ्जातैः कण्ठाद्याभरणैरपि मुकुटेनापि चित्रेण कुण्डलाद्यैः सहस्रशः विराजिता ह्यनोपम्या रूपाभूषणभूषणा जननी सर्वजगतो द्वष्टवर्षा चिरन्तनी तया समेतं पुरुषं तत्पतिं तद्गुणाधिकं ब्रह्मादीनां प्रभुं नाना सर्वभूषणभूषितं द्वीपि चर्मावृतं शश्वत् अथवापि दिगम्बरं भस्मोद्धूलितसर्वाङ्गं ब्रह्ममूर्घौघमालिनं तथैव चन्द्रखण्डेन विराजितजटातटं
गङ्गाधरं स्मेरमुखं गोक्षीरधवलोज्ज्वलं कन्दर्पकोटिसदृशं सूर्यकोटिसमप्रभं सृष्टिस्थ्यन्तकरणं सृष्टिस्थ्यन्तवर्जितं पूर्णेन्दुवेदनाम्भोजं सूर्यसोमाग्निवर्चसं सर्वाङ्गसुन्दरं कम्बु ग्रीवं चातिमनोहरम् आजानुबाहुं पुरुषं नागयज्ञोपवीतिनं पद्मासनसमासीनं नासाग्रन्यस्तलोचनं वामदेवं महादेवं गुरूणां प्रथमं गुरुं स्वयं ज्योतिः स्वरूपं तम् आनन्दात्मानमद्वयं यतो हिरण्यगर्भोऽयं विराजो जनकः पुमान् जातः समस्तदेवानाम् अन्येषां च नियामकः नीलकण्ठममुं देवं विश्वेशं पापनाशनं हृदि पद्मेऽथवा सूर्ये वहनौ वा चन्द्रमण्डले कैलासादिगिरौ वापि चिन्तयेद्योगमाश्रितः एवं चिन्तयतस्तस्य योगिनो मानसं यदा जातं तदा सर्व प्रपञ्चरहितं शिवं प्रपञ्चकरणं देव मवाङ्मनसगोचरं प्रयाति स्वात्मना योगी पुरुषं दिव्यमद्भुतं तमसः स्वात्ममोहस्य परं तेन विवर्जितं साक्षिणं सर्वबुद्धीनां बुद्ध्यादिपरिवर्जितम् उमासहायो भगवान् सगुणः परिकीर्तितः निर्गुणश्च स एवायं न यतोऽन्योऽस्ति कश्चन ब्रह्मा विष्णुस्तथा रुद्रः शक्रो देवसमन्वितः अग्निः सूर्यस्तथाकाशः कालः सृष्ट्यादिकारणम् एकादशेन्द्रियाण्यन्तः करणं च चतुर्विधम् प्राणाः पञ्चमहाभूता पञ्चकेन समन्विताः दिशश्च प्रदिशस्तद्वत् उपरिष्टादधोऽपि च स्वेदजादीनि भूतानि ब्रह्माण्डं च विराड्वपुः विराड् हिरण्यगर्भश्च जीव ईश्वर एव च माया तत्कार्यमखिलं वर्तते सदसच्च यच्च भूतं यच्च भव्यं तत्सर्वं स महेश्वरः। श्री उमामहेश्वर देवार्पणमस्तु। उमा भगवती येयं ब्रह्मविद्येति कीर्तिता रूपयौवनसम्पन्ना वधूर्भूत्वात्र शास्थिता नानाजातिवधूनां हि बिम्बभूता महेश्वरी यस्याः प्रसादतः सर्वः स्वर्गं मोक्षं च गच्छति इह लोके सुखं तद्वत्
जन्तुर्देवादिकोऽपि वा ब्रह्मा विष्णुस्तथा रुद्र शक्राद्याः सर्वदेवताः कटाक्षपाततो यस्य भवन्ति न भवन्ति च पीनान्नतस्तनी प्रौढ जघना च कृशोदरी चन्द्राननामीननेत्रा केशभ्रमरमण्डिता सर्वाङ्गसुन्दरी देवी धैर्यपुञ्जविनाशिनी काञ्चीगुणेन चित्रेण वलयाङ्गदनूपुरेः हरिमुक्तादिसञ्जातैः कण्ठाद्याभरणैरपि मुकुटेनापि चित्रेण कुण्डलाद्यैः सहस्रशः विराजिता ह्यनोपम्य रूपाभूषणभूषणा जननी सर्वजगतो द्वष्ट्वर्षा चिरन्तनी तया समेतं पुरुषं तत्पतिं तद्गुणाधिकं ब्रह्मादीनां प्रभुं नाना सर्वभूषणभूषितं द्विपिचर्मावृतं शश्वत् अथवापि दिगम्बरं भस्मोद्धूलितसर्वाङ्गं ब्रह्ममूर्घौघमालिनं तथैव चन्द्रखण्डेन विराजितजटातटं गङ्गाधरं स्मेरमुखं गोक्षीरधवलोज्ज्वलं कन्दर्पकोटिसदृशं सूर्यकोटिसमप्रभं सृष्टिस्थ्यन्तकरणं सृष्टिस्थ्यन्तवर्जितं पूर्णेन्दुवेदनाम्भोजं सूर्यसोमाग्निवर्चसं सर्वाङ्गसुन्दरं कम्बू ग्रीवं चातिमनोहरम् आजानुबाहुं पुरुषं नागयज्ञोपवीतिनं पद्मासनसमासीनं नासाग्रन्यस्तलोचनं वामदेवं महादेवं गुरूणां प्रथमं गुरुं स्वयं ज्योतिः स्वरूपं तम् आनन्दात्मानमद्वयं यतो हिरण्यगर्भोऽयं विराजो जनकः पुमान् जातः समस्तदेवानाम् अन्येषां च नियामकः नीलकण्ठममुं देवं विश्वेशं पापनाशनं हृदि पद्मेऽथवा सूर्ये वहनौ वा चन्द्रमण्डले कैलासादिगिरौ वापि चिन्तयेद्योगमाश्रितः एवं चिन्तयतस्तस्य योगिनो मानसं स्थिरं यदा जातं तदा सर्व प्रपञ्चरहितं शिवं प्रपञ्चकरणं देव मवाङ्मनसगोचरं प्रयाति स्वात्मना योगी पुरुषं दिव्यमद्भुतं तमसः स्वात्ममोहस्य परं तेन विवर्जितं साक्षिणं सर्वबुद्धीनां बुद्ध्यादिपरिवर्जितम् उमासहायो भगवान् सगुणः परिकीर्तितः
निर्गुणश्च स एवायं न यतोऽन्योऽस्ति कश्चन ब्रह्मा विष्णुस्तथा रुद्रः शक्रो देवसमन्वितः अग्निः सूर्यस्तथाकाशः कालः सृष्ट्यादिकारणम् एकादशेन्द्रियाण्यन्तः करणं च चतुर्विधाम् प्राणाः पञ्चमहाभूता पञ्चकेन समन्विताः दिशश्च प्रदिशस्तद्वत् उपरिष्टादधोऽपि च स्वेदजादीनि भूतानि ब्रह्माण्डं च विराड्वपुः विराड् हिरण्यगर्भश्च जीव ईश्वर एव च माया तत्कार्यमखिलं वर्तते सदसच्च यच्च भूतं यच्च भव्यं तत्सर्वं स महेश्वरः। श्री उमा महेश्वर देवार्पणमस्तु। उमा भगवती येयं ब्रह्मविद्येति कीर्तिता रूपयौवनसम्पन्ना वधूर्भूत्वात्र शास्थिता नानाजातिवधूनां हि बिम्बभूता महेश्वरी यस्याः प्रसादतः सर्वः स्वर्गं मोक्षं च गच्छति इह लोके सुखं तद्वत् जन्तुर्देवादिकोऽपि वा ब्रह्मा विष्णुस्तथा रुद्र शक्राद्याः सर्वदेवताः कटाक्षपाततो यस्या भवन्ति न भवन्ति च पीनान्नतस्तनी प्रौढ जघना च कृशोदरी चन्द्राननामीननेत्रा केशभ्रमरमण्डिता सर्वाङ्गसुन्दरी देवी धैर्यपुञ्जविनाशिनी काञ्चीगुणेन चित्रेण वलयाङ्गदनूपुरेः हरिमुक्तादिसञ्जातैः कण्ठाद्याभरणैरपि मुकुटेनापि चित्रेण कुण्डलाद्यैः सहस्रशः विराजिता ह्यनोपम्या रूपाभूषणभूषणा जननी सर्वजगतो द्वष्टवर्षा चिरन्तनी तया समेतं पुरुषं तत्पतिं तद्गुणाधिकं ब्रह्मादीनां प्रभुं नाना सर्वभूषणभूषितं द्विपिचर्मावृतं शश्वत् अथवापि दिगम्बरं भस्मोद्धूलितसर्वाङ्गं ब्रह्ममूर्घौघमालिनं तथैव चन्द्रखण्डेन विराजितजटातटं गङ्गाधरं स्मेरमुखं गोक्षीरधवलोज्ज्वलं कन्दर्पकोटिसदृशं सूर्यकोटिसमप्रभं सृष्टिस्थ्यन्तकरणं सृष्टिस्थ्यन्तवर्जितं पूर्णेन्दुवेदनाम्भोजं सूर्यसोमाग्निवर्चसं सर्वाङ्गसुन्दरं कम्बू ग्रीवं चातिमनोहरम् आजानुबाहुं पुरुषं नागयज्ञोपवीतिनं
पद्मासनसमासीनं नासाग्रन्यस्तलोचनं वामदेवं महादेवं गुरूणां प्रथमं गुरुं स्वयं ज्योतिः स्वरूपं तम् आनन्दात्मानमद्वयं यतो हिरण्यगर्भोऽयं विराजो जनकः पुमान् जातः समस्तदेवानाम् अन्येषां च नियामकः नीलकण्ठममुं देवं विश्वेशं पापनाशनं हृदि पद्मेऽथवा सूर्ये वहनौ वा चन्द्रमण्डले कैलासादिगिरौ वापि चिन्तयेद्योगमाश्रितः एवं चिन्तयतस्तस्य योगिनो मानसं यदा जातं तदा सर्व प्रपञ्चरहितं शिवं प्रपञ्चकरणं देव मवाङ्मनसगोचरं प्रयाति स्वात्मना योगी पुरुषं दिव्यमद्भुतं तमसः स्वात्ममोहस्य परं तेन विवर्जितं साक्षिणं सर्वबुद्धीनां बुद्ध्यादिपरिवर्जितम् उमासहायो भगवान् सगुणः परिकीर्तितः निर्गुणश्च स एवायं न यतोऽन्योऽस्ति कश्चन ब्रह्मा विष्णुस्तथा रुद्रः शक्रो देवसमन्वितः अग्निः सूर्यस्तथाकाशः कालः सृष्ट्यादिकारणम् एकादशेन्द्रियाण्यन्तः करणं च चतुर्विधाम् प्राणाः पञ्चमहाभूता पञ्चकेन समन्विताः दिशश्च प्रदिशस्तद्वत् उपरिष्टादधोऽपि च स्वेदजादीनि भूतानि ब्रह्माण्डं च विराड्वपुः विराड् हिरण्यगर्भश्च जीव ईश्वर एव च माया तत्कार्यमखिलं वर्तते सदसच्च यच्च भूतं यच्च भव्यं तत्सर्वं स महेश्वरः। श्री उमा महेश्वर देवार्पणमस्तु। उमा भगवती येयं ब्रह्मविद्येति कीर्तिता रूपयौवनसम्पन्ना वधूर्भूत्वात्र शास्थिता नानाजातिवधूनां हि बिम्बभूता महेश्वरी यस्याः प्रसादतः सर्वः स्वर्गं मोक्षं च गच्छति इह लोके सुखं तद्वत् जन्तुर्देवादिकोऽपि वा ब्रह्मा विष्णुस्तथा रुद्र शक्राद्याः सर्वदेवताः कटाक्षपाततो यस्या भवन्ति न भवन्ति च पीनान्नतस्तनी प्रौढ जघना च कृशोदरी चन्द्राननामीननेत्रा केशभ्रमरमण्डिता सर्वाङ्गसुन्दरी देवी धैर्यपुञ्जविनाशिनी काञ्चीगुणेन चित्रेण
वलयाङ्गदनूपुरेः हरिमुक्तादिसञ्जातैः कण्ठाद्याभरणैरपि मुकुटेनापि चित्रेण कुण्डलाद्यैः सहस्रशः विराजिता ह्यनोपम्या रूपाभूषणभूषणा जननी सर्वजगतो द्वष्ट्वर्षा चिरन्तनी तया समेतं पुरुषं तत्पतिं तद्गुणाधिकं ब्रह्मादीनां प्रभुं नाना सर्वभूषणभूषितं द्विपिचर्मावृतं शश्वत् अथवापि दिगम्बरं भस्मोद्धूलितसर्वाङ्गं ब्रह्ममूर्घौघमालिनं तथैव चन्द्रखण्डेन विराजितजटातटं गङ्गाधरं स्मेरमुखं गोक्षीरधवलोज्ज्वलं कन्दर्पकोटिसदृशं सूर्यकोटिसमप्रभं सृष्टिस्थ्यन्तकरणं सृष्टिस्थ्यन्तवर्जितं पूर्णेन्दुवेदनाम्भोजं सूर्यसोमाग्निवर्चसं सर्वाङ्गसुन्दरं कम्बू ग्रीवं चातिमनोहरम् आजानुबाहुं पुरुषं नागयज्ञोपवीतिनं पद्मासनसमासीनं नासाग्रन्यस्तलोचनं वामदेवं महादेवं गुरूणां प्रथमं गुरुं स्वयं ज्योतिः स्वरूपं तम् आनन्दात्मानमद्वयं यतो हिरण्यगर्भोऽयं विराजो जनकः पुमान् जातः समस्तदेवानाम् अन्येषां च नियामकः नीलकण्ठममुं देवं विश्वेशं पापनाशनं हृदि पद्मेऽथवा सूर्ये वहनौ वा चन्द्रमण्डले कैलासादिगिरौ वापि चिन्तयेद्योगमाश्रितः एवं चिन्तयतस्तस्य योगिनो मानसं यदा जातं तदा सर्व प्रपञ्चरहितं शिवं प्रपञ्चकरणं देव मवाङ्मनसगोचरं प्रयाति स्वात्मना योगी पुरुषं दिव्यमद्भुतं तमसः स्वात्ममोहस्य परं तेन विवर्जितं साक्षिणं सर्वबुद्धीनां बुद्ध्यादिपरिवर्जितम् उमासहायो भगवान् सगुणः परिकीर्तितः निर्गुणश्च स एवायं न यतोऽन्योऽस्ति कश्चन ब्रह्मा विष्णुस्तथा रुद्रः शक्रो देवसमन्वितः अग्निः सूर्यस्तथाकाशः कालः सृष्ट्यादिकारणम् एकादशेन्द्रियाण्यन्तः करणं च चतुर्विधम् प्राणाः पञ्चमहाभूता पञ्चकेन समन्विताः दिशश्च प्रदिशस्तद्वत्
उपरिष्टादधोऽपि च स्वेदजादीनि भूतानि ब्रह्माण्डं च विराड्वपुः विराड् हिरण्यगर्भश्च जीव ईश्वर एव च माया तत्कार्यमखिलं वर्तते सदसच्च यच्च भूतं यच्च भव्यं तत्सर्वं स महेश्वरः। श्री उमा महेश्वर देवार्पणमस्तु। उमा भगवती येयं ब्रह्मविद्येति कीर्तिता रूपयौवनसम्पन्ना वधूर्भूत्वात्र शास्थिता नानाजातिवधूनां हि बिम्बभूता महेश्वरी यस्याः प्रसादतः सर्वः स्वर्गं मोक्षं च गच्छति इह लोके सुखं तद्वत् जन्तुर्देवादिकोऽपि वा ब्रह्मा विष्णुस्तथा रुद्र शक्राद्याः सर्वदेवताः कटाक्षपाततो यस्या भवन्ति न भवन्ति च पीनान्नतस्तनी प्रौढ जघना च कृशोदरी चन्द्राननामीननेत्रा केशभ्रमरमण्डिता सर्वाङ्गसुन्दरी देवी धैर्यपुञ्जविनाशिनी काञ्चीगुणेन चित्रेण वलयाङ्गदनूपुरेः हरिमुक्तादिसञ्जातैः कण्ठाद्याभरणैरपि मुकुटेनापि चित्रेण कुण्डलाद्यैः सहस्रशः विराजिता ह्यनोपम्या रूपाभूषणभूषणा जननी सर्वजगतो द्वष्टवर्षा चिरन्तनी तया समेतं पुरुषं तत्पतिं तद्गुणाधिकं ब्रह्मादीनां प्रभुं नाना सर्वभूषणभूषितं द्विपिचर्मावृतं शश्वत् अथवापि दिगम्बरं भस्मोद्धूलितसर्वाङ्गं ब्रह्ममूर्घौघमालिनं तथैव चन्द्रखण्डेन विराजितजटातटं गङ्गाधरं स्मेरमुखं गोक्षीरधवलोज्ज्वलं कन्दर्पकोटिसदृशं सूर्यकोटिसमप्रभं सृष्टिस्थ्यन्तकरणं सृष्टिस्थ्यन्तवर्जितं पूर्णेन्दुवेदनाम्भोजं सूर्यसोमाग्निवर्चसं सर्वाङ्गसुन्दरं कम्बू ग्रीवं चातिमनोहरम् आजानुबाहुं पुरुषं नागयज्ञोपवीतिनं पद्मासनसमासीनं नासाग्रन्यस्तलोचनं वामदेवं महादेवं गुरूणां प्रथमं गुरुं स्वयं ज्योतिः स्वरूपं तं आनन्दात्मानमद्वयं यतो हिरण्यगर्भोऽयं विराजो जनकः पुमान् जातः समस्तदेवानाम् अन्येषां च नियामकः
नीलकण्ठममुं देवं विश्वेशं पापनाशनं हृदि पद्मेऽथवा सूर्ये वहनौ वा चन्द्रमण्डले कैलासादिगिरौ वापि चिन्तयेद्योगमाश्रितः एवं चिन्तयतस्तस्य योगिनो मानसं यदा जातं तदा सर्व प्रपञ्चरहितं शिवं प्रपञ्चकरणं देव मवाङ्मनसगोचरं प्रयाति स्वात्मना योगी पुरुषं दिव्यमद्भुतं तमसः स्वात्ममोहस्य परं तेन विवर्जितं साक्षिणं सर्वबुद्धीनां बुद्ध्यादिपरिवर्जितम् उमासहायो भगवान् सगुणः परिकीर्तितः निर्गुणश्च स एवायं न यतोऽन्योऽस्ति कश्चन ब्रह्मा विष्णुस्तथा रुद्रः शक्रो देवसमन्वितः अग्निः सूर्यस्तथाकाशः कालः सृष्ट्यादिकारणम् एकादशेन्द्रियाण्यन्तः करणं च चतुर्विधाम् प्राणाः पञ्चमहाभूत पञ्चकेन समन्विताः दिशश्च प्रदिशस्तद्वत् उपरिष्टादधोऽपि च स्वेदजादीनि भूतानि ब्रह्माण्डं च विराड्वपुः विराड् हिरण्यगर्भश्च जीव ईश्वर एव च माया तत्कार्यमखिलं वर्तते सदसच्च यच्च भूतं यच्च भव्यं तत्सर्वं स महेश्वरः। श्री उमा महेश्वर देवार्पणमस्तु। उमा भगवती येयं ब्रह्मविद्येति कीर्तिता रूपयौवनसम्पन्ना वधूर्भूत्वात्र शास्थिता नानाजातिवधूनां हि बिम्बभूता महेश्वरी यस्याः प्रसादतः सर्वः स्वर्गं मोक्षं च गच्छति इह लोके सुखं तद्वत् जन्तुर्देवादिकोऽपि वा ब्रह्मा विष्णुस्तथा रुद्र शक्राद्याः सर्वदेवताः कटाक्षपाततो यस्या भवन्ति न भवन्ति च पीनान्नतस्तनी प्रौढ जघना च कृशोदरी चन्द्राननामीननेत्रा केशभ्रमरमण्डिता सर्वाङ्गसुन्दरी देवी धैर्यपुञ्जविनाशिनी काञ्चीगुणेन चित्रेण वलयाङ्गदनूपुरेः हरिमुक्तादिसञ्जातैः कण्ठाद्याभरणैरपि मुकुटेनापि चित्रेण कुण्डलाद्यैः सहस्रशः विराजिता ह्यनोपम्या रूपाभूषणभूषणा जननी सर्वजगतो द्वष्टवर्षा चिरन्तनी तया समेतं पुरुषं तत्पतिं तद्गुणाधिकं
ब्रह्मादीनां प्रभुं नाना सर्वभूषणभूषितं द्विपिचरमावृतं शश्वत् अथवापि दिगम्बरं भस्मोद्धूलितसर्वाङ्गं ब्रह्ममूर्घौघमालिनं तथैव चन्द्रखण्डेन विराजितजटातटं गङ्गाधरं स्मेरमुखं गोक्षीरधवलोज्ज्वलं कन्दर्पकोटिसदृशं सूर्यकोटिसमप्रभं सृष्टिस्थ्यन्तकरणं सृष्टिस्थ्यन्तवर्जितं पूर्णेन्दुवेदनाम्भोजं सूर्यसोमाग्निवर्चसं सर्वाङ्गसुन्दरं कम्बू ग्रीवं चातिमनोहरम् आजानुबाहुं पुरुषं नागयज्ञोपवीतिनं पद्मासनसमासीनं नासाग्रन्यस्तलोचनं वामदेवं महादेवं गुरूणां प्रथमं गुरुं स्वयं ज्योतिः स्वरूपं तम् आनन्दात्मानमद्वयं यतो हिरण्यगर्भोऽयं विराजो जनकः पुमान् जातः समस्तदेवानाम् अन्येषां च नियामकः नीलकण्ठममुं देवं विश्वेशं पापनाशनं हृदि पद्मेऽथवा सूर्ये वहनौ वा चन्द्रमण्डले कैलासादिगिरौ वापि चिन्तयेद्योगमाश्रितः एवं चिन्तयतस्तस्य योगिनो मानसं यदा जातं तदा सर्व प्रपञ्चरहितं शिवं प्रपञ्चकरणं देव मवाङ्मनसगोचरं प्रयाति स्वात्मना योगी पुरुषं दिव्यमद्भुतं तमसः स्वात्ममोहस्य परं तेन विवर्जितं साक्षिणं सर्वबुद्धीनां बुद्ध्यादिपरिवर्जितम् उमासहायो भगवान् सगुणः परिकीर्तितः निर्गुणश्च स एवायं न यतोऽन्योऽस्ति कश्चन ब्रह्मा विष्णुस्तथा रुद्रः शक्रो देवसमन्वितः अग्निः सूर्यस्तथाकाशः कालः सृष्ट्यादिकारणम् एकादशेन्द्रियाण्यन्तः करणं च चतुर्विधाम् प्राणाः पञ्चमहाभूत पञ्चकेन समन्विताः दिशश्च प्रदिशस्तद्वत् उपरिष्टादधोऽपि च स्वेदजादीनि भूतानि ब्रह्माण्डं च विराड्वपुः विराड् हिरण्यगर्भश्च जीव ईश्वर एव च माया तत्कार्यमखिलं वर्तते सदसच्च यच्च भूतं यच्च भव्यं तत्सर्वं स महेश्वरः। श्री उमा महेश्वर देवार्पणमस्तु। उमा भगवती येयं
ब्रह्मविद्येति कीर्तिता रूपयौवनसम्पन्ना वधूर्भूत्वात्र शास्थिता नानाजातिवधूनां हि बिम्बभूता महेश्वरी यस्याः प्रसादतः सर्वः स्वर्गं मोक्षं च गच्छति इह लोके सुखं तद्वत् जन्तुर्देवादिकोऽपि वा ब्रह्मा विष्णुस्तथा रुद्र शक्राद्याः सर्वदेवताः कटाक्षपाततो यस्या भवन्ति न भवन्ति च पीनान्नतस्तनी प्रौढ जघना च कृशोदरी चन्द्राननामीननेत्रा केशभ्रमरमण्डिता सर्वाङ्गसुन्दरी देवी धैर्यपुञ्जविनाशिनी काञ्चीगुणेन चित्रेण वलयाङ्गदनूपुरेः हरिमुक्तादिसञ्जातैः कण्ठाद्याभरणैरपि मुकुटेनापि चित्रेण कुण्डलाद्यैः सहस्रशः विराजिता ह्यनोपम्या रूपाभूषणभूषणा जननी सर्वजगतो द्वष्ट्वर्षा चिरन्तनी तया समेतं पुरुषं तत्पतिं तद्गुणाधिकं ब्रह्मादीनां प्रभुं नाना सर्वभूषणभूषितं द्विपिचर्मावृतं शश्वत् अथवापि दिगम्बरं भस्मोद्धूलितसर्वाङ्गं ब्रह्ममूर्घौघमालिनं तथैव चन्द्रखण्डेन विराजितजटातटं गङ्गाधरं स्मेरमुखं गोक्षीरधवलोज्ज्वलं कन्दर्पकोटिसदृशं सूर्यकोटिसमप्रभं सृष्टिस्थ्यन्तकरणं सृष्टिस्थ्यन्तवर्जितं पूर्णेन्दुवेदनाम्भोजं सूर्यसोमाग्निवर्चसं सर्वाङ्गसुन्दरं कम्बू ग्रीवं चातिमनोहरम् आजानुबाहुं पुरुषं नागयज्ञोपवीतिनं पद्मासनसमासीनं नासाग्रन्यस्तलोचनं वामदेवं महादेवं गुरूणां प्रथमं गुरुं स्वयं ज्योतिः स्वरूपं तम् आनन्दात्मानमद्वयं यतो हिरण्यगर्भोऽयं विराजो जनकः पुमान् जातः समस्तदेवानाम् अन्येषां च नियामकः नीलकण्ठममुं देवं विश्वेशं पापनाशनं हृदि पद्मेऽथवा सूर्ये वहनौ वा चन्द्रमण्डले कैलासादिगिरौ वापि चिन्तयेद्योगमाश्रितः एवं चिन्तयतस्तस्य योगिनो मानसं स्थिरं यदा जातं तदा सर्व प्रपञ्चरहितं शिवं प्रपञ्चकरणं देव मवाङ्मनसगोचरं
प्रयाति स्वात्मना योगी पुरुषं दिव्यमद्भुतं तमसः स्वात्ममोहस्य परं तेन विवर्जितं साक्षिणं सर्वबुद्धीनां बुद्ध्यादिपरिवर्जितम् उमासहायो भगवान् सगुणः परिकीर्तितः निर्गुणश्च स एवायं न यतोऽन्योऽस्ति कश्चन ब्रह्मा विष्णुस्तथा रुद्रः शक्रो देवसमन्वितः अग्निः सूर्यस्तथाकाशः कालः सृष्ट्यादिकारणम् एकादशेन्द्रियाण्यन्तः करणं च चतुर्विधाम् प्राणाः पञ्चमहाभूता पञ्चकेन समन्विताः दिशश्च प्रदिशस्तद्वत् उपरिष्टादधोऽपि च स्वेदजादीनि भूतानि ब्रह्माण्डं च विराड्वपुः विराड् हिरण्यगर्भश्च जीव ईश्वर एव च माया तत्कार्यमखिलं वर्तते सदसच्च यच्च भूतं यच्च भव्यं तत्सर्वं स महेश्वरः। श्री उमा महेश्वर देवार्पणमस्तु। उमा भगवती येयं ब्रह्मविद्येति कीर्तिता रूपयौवनसम्पन्ना वधूर्भूत्वात्र शास्थिता नानाजातिवधूनां हि बिम्बभूता महेश्वरी यस्याः प्रसादतः सर्वः स्वर्गं मोक्षं च गच्छति इह लोके सुखं तद्वत् जन्तुर्देवादिकोऽपि वा ब्रह्मा विष्णुस्तथा रुद्र शक्राद्याः सर्वदेवताः कटाक्षपाततो यस्या भवन्ति न भवन्ति च पीनान्नतस्तनी प्रौढ जघना च कृशोदरी चन्द्राननामीननेत्रा केशभ्रमरमण्डिता सर्वाङ्गसुन्दरी देवी धैर्यपुञ्जविनाशिनी काञ्चीगुणेन चित्रेण वलयाङ्गदनूपुरेः हरिमुक्तादिसञ्जातैः कण्ठाद्याभरणैरपि मुकुटेनापि चित्रेण कुण्डलाद्यैः सहस्रशः विराजिता ह्यनोपम्या रूपाभूषणभूषणा जननी सर्वजगतो द्वष्टवर्षा चिरन्तनी तया समेतं पुरुषं तत्पतिं तद्गुणाधिकं ब्रह्मादीनां प्रभुं नाना सर्वभूषणभूषितं द्विपिचरमावृतं शश्वत् अथवापि दिगम्बरं भस्मोद्धूलितसर्वाङ्गं ब्रह्ममूर्घौघमालिनं तथैव चन्द्रखण्डेन विराजितजटातटं गङ्गाधरं स्मेरमुखं गोक्षीरधवलोज्ज्वलं कन्दर्पकोटिसदृशं सूर्यकोटिसमप्रभं
सृष्टिस्थ्यन्तकरणं सृष्टिस्थ्यन्तवर्जितं पूर्णेन्दुवेदनाम्भोजं सूर्यसोमाग्निवर्चसं सर्वाङ्गसुन्दरं कम्बु ग्रीवं चातिमनोहरम् आजानुबाहुं पुरुषं नागयज्ञोपवीतिनं पद्मासनसमासीनं नासाग्रन्यस्तलोचनं वामदेवं महादेवं गुरूणां प्रथमं गुरुं स्वयं ज्योतिः स्वरूपं तम् आनन्दात्मानमद्वयं यतो हिरण्यगर्भोऽयं विराजो जनकः पुमान् जातः समस्तदेवानाम् अन्येषां च नियामकः नीलकण्ठममुं देवं विश्वेशं पापनाशनं हृदि पद्मेऽथवा सूर्ये वहनौ वा चन्द्रमण्डले कैलासादिगिरौ वापि चिन्तयेद्योगमाश्रितः एवं चिन्तयतस्तस्य योगिनो मानसं यदा जातं तदा सर्व प्रपञ्चरहितं शिवं प्रपञ्चकरणं देव मवाङ्मनसगोचरं प्रयाति स्वात्मना योगी पुरुषं दिव्यमद्भुतं तमसः स्वात्ममोहस्य परं तेन विवर्जितं साक्षिणं सर्वबुद्धीनां बुद्ध्यादिपरिवर्जितम् उमासहायो भगवान् सगुणः परिकीर्तितः निर्गुणश्च स एवायं न यतोऽन्योऽस्ति कश्चन ब्रह्मा विष्णुस्तथा रुद्रः शक्रो देवसमन्वितः अग्निः सूर्यस्तथाकाशः कालः सृष्ट्यादिकारणम् एकादशेन्द्रियाण्यन्तः करणं च चतुर्विधम् प्राणाः पञ्चमहाभूता पञ्चकेन समन्विताः दिशश्च प्रदिशस्तद्वत् उपरिष्टादधोऽपि च स्वेदजादीनि भूतानि ब्रह्माण्डं च विराड्वपुः विराड् हिरण्यगर्भश्च जीव ईश्वर एव च माया तत्कार्यमखिलं वर्तते सदसच्च यच्च भूतं यच्च भव्यं तत्सर्वं स महेश्वरः। श्री उमा महेश्वर देवार्पणमस्तु। उमा भगवती येयं ब्रह्मविद्येति कीर्तिता रूपयौवनसम्पन्ना वधूर्भूत्वात्र शास्थिता नानाजातिवधूनां हि बिम्बभूता महेश्वरी यस्याः प्रसादतः सर्वः स्वर्गं मोक्षं च गच्छति इह लोके सुखं तद्वत् जन्तुर्देवादिकोऽपि वा ब्रह्मा विष्णुस्तथा रुद्र शक्राद्याः सर्वदेवताः कटाक्षपाततो यस्य
भवन्ति न भवन्ति च पीनान्नतस्तनी प्रौढ जघना च कृशोदरी चन्द्राननामीननेत्रा केशभ्रमरमण्डिता सर्वाङ्गसुन्दरी देवी धैर्यपुञ्जविनाशिनी काञ्चीगुणेन चित्रेण वलयाङ्गदनूपुरेः हरिमुक्तादिसञ्जातैः कण्ठाद्याभरणैरपि मुकुटेनापि चित्रेण कुण्डलाद्यैः सहस्रशः विराजिता ह्यनोपम्या रूपाभूषणभूषणा जननी सर्वजगतो द्वष्ट्वर्षा चिरन्तनी तया समेतं पुरुषं तत्पतिं तद्गुणाधिकं ब्रह्मादीनां प्रभुं नाना सर्वभूषणभूषितं द्विपिचरमावृतं शश्वत् अथवापि दिगम्बरं भस्मोद्धूलितसर्वाङ्गं ब्रह्ममूर्घौघमालिनं तथैव चन्द्रखण्डेन विराजितजटातटं गङ्गाधरं स्मेरमुखं गोक्षीरधवलोज्ज्वलं कन्दर्पकोटिसदृशं सूर्यकोटिसमप्रभं सृष्टिस्थ्यन्तकरणं सृष्टिस्थ्यन्तवर्जितं पूर्णेन्दुवेदनाम्भोजं सूर्यसोमाग्निवर्चसं सर्वाङ्गसुन्दरं कम्बू ग्रीवं चातिमनोहरम् आजानुबाहुं पुरुषं नागयज्ञोपवीतिनं पद्मासनसमासीनं नासाग्रन्यस्तलोचनं वामदेवं महादेवं गुरूणां प्रथमं गुरुं स्वयं ज्योतिः स्वरूपं तम् आनन्दात्मानमद्वयं यतो हिरण्यगर्भोऽयं विराजो जनकः पुमान् जातः समस्तदेवानाम् अन्येषां च नियामकः नीलकण्ठममुं देवं विश्वेशं पापनाशनं हृदि पद्मेऽथवा सूर्ये वहनौ वा चन्द्रमण्डले कैलासादिगिरौ वापि चिन्तयेद्योगमाश्रितः एवं चिन्तयतस्तस्य योगिनो मानसं यदा जातं तदा सर्व प्रपञ्चरहितं शिवं प्रपञ्चकरणं देव मवाङ्मनसगोचरं प्रयाति स्वात्मना योगी पुरुषं दिव्यमद्भुतं तमसः स्वात्ममोहस्य परं तेन विवर्जितं साक्षिणं सर्वबुद्धीनां बुद्ध्यादिपरिवर्जितम् उमासहायो भगवान् सगुणः परिकीर्तितः निर्गुणश्च स एवायं न यतोऽन्योऽस्ति कश्चन ब्रह्मा विष्णुस्तथा रुद्रः
शक्रो देवसमन्वितः अग्निः सूर्यस्तथाकाशः कालः सृष्ट्यादिकारणम् एकादशेन्द्रियाण्यन्तः करणं च चतुर्विधाम् प्राणाः पञ्चमहाभूता पञ्चकेन समन्विताः दिशश्च प्रदिशस्तद्वत् उपरिष्टादधोऽपि च स्वेदजादीनि भूतानि ब्रह्माण्डं च विराड्वपुः विराड् हिरण्यगर्भश्च जीव ईश्वर एव च माया तत्कार्यमखिलं वर्तते सदसच्च यच्च भूतं यच्च भव्यं तत्सर्वं स महेश्वरः। श्री उमा महेश्वर देवार्पणमस्तु। उमा भगवती येयं ब्रह्मविद्येति कीर्तिता रूपयौवनसम्पन्ना वधूर्भूत्वात्र शास्थिता नानाजातिवधूनां हि बिम्बभूता महेश्वरी यस्याः प्रसादतः सर्वः स्वर्गं मोक्षं च गच्छति इह लोके सुखं तद्वत् जन्तुर्देवादिकोऽपि वा ब्रह्मा विष्णुस्तथा रुद्र शक्राद्याः सर्वदेवताः कटाक्षपाततो यस्या भवन्ति न भवन्ति च पीनान्नतस्तनी प्रौढ जघना च कृशोदरी चन्द्राननामीननेत्रा केशभ्रमरमण्डिता सर्वाङ्गसुन्दरी देवी धैर्यपुञ्जविनाशिनी काञ्चीगुणेन चित्रेण वलयाङ्गदनूपुरेः हरिमुक्तादिसञ्जातैः कण्ठाद्याभरणैरपि मुकुटेनापि चित्रेण कुण्डलाद्यैः सहस्रशः विराजिता ह्यनोपम्या रूपाभूषणभूषणा जननी सर्वजगतो द्वष्ट्वर्षा चिरन्तनी तया समेतं पुरुषं तत्पतिं तद्गुणाधिकं ब्रह्मादीनां प्रभुं नाना सर्वभूषणभूषितं द्विपिचर्मावृतं शश्वत् अथवापि दिगम्बरं भस्मोद्धूलितसर्वाङ्गं ब्रह्ममूर्घौघमालिनं तथैव चन्द्रखण्डेन विराजितजटातटं गङ्गाधरं स्मेरमुखं गोक्षीरधवलोज्ज्वलं कन्दर्पकोटिसदृशं सूर्यकोटिसमप्रभं सृष्टिस्थ्यन्तकरणं सृष्टिस्थ्यन्तवर्जितं पूर्णेन्दुवेदनाम्भोजं सूर्यसोमाग्निवर्चसं सर्वाङ्गसुन्दरं कम्बू ग्रीवं चातिमनोहरम् आजानुबाहुं पुरुषं नागयज्ञोपवीतिनं पद्मासनसमासीनं नासाग्रन्यस्तलोचनं वामदेवं महादेवं
गुरूणां प्रथमं गुरुं स्वयं ज्योतिः स्वरूपं तम् आनन्दात्मानमद्वयम् यतो हिरण्यगर्भोऽयं विराजो जनकः पुमान् जातः समस्तदेवानाम् अन्येषां च नियामकः नीलकण्ठममुं देवं विश्वेशं पापनाशनं हृदि पद्मेऽथवा सूर्ये वहनौ वा चन्द्रमण्डले कैलासादिगिरौ वापि चिन्तयेद्योगमाश्रितः एवं चिन्तयतस्तस्य योगिनो मानसं स्थिरं यदा जातं तदा सर्व प्रपञ्चरहितं शिवं प्रपञ्चकरणं देव मवाङ्मनसगोचरं प्रयाति स्वात्मना योगी पुरुषं दिव्यमद्भुतं तमसः स्वात्ममोहस्य परं तेन विवर्जितं साक्षिणं सर्वबुद्धीनां बुद्ध्यादिपरिवर्जितम् उमासहायो भगवान् सगुणः परिकीर्तितः निर्गुणश्च स एवायं न यतोऽन्योऽस्ति कश्चन ब्रह्मा विष्णुस्तथा रुद्रः शक्रो देवसमन्वितः अग्निः सूर्यस्तथाकाशः कालः सृष्ट्यादिकारणम् एकादशेन्द्रियाण्यन्तः करणं च चतुर्विधम् प्राणाः पञ्चमहाभूत पञ्चकेन समन्विताः दिशश्च प्रदिशस्तद्वत् उपरिष्टादधोऽपि च स्वेदजादीनि भूतानि ब्रह्माण्डं च विराड्वपुः विराड् हिरण्यगर्भश्च जीव ईश्वर एव च माया तत्कार्यमखिलं वर्तते सदसच्च यच्च भूतं यच्च भव्यं तत्सर्वं स महेश्वरः। श्री उमा महेश्वर देवार्पणमस्तु।